नारायण परब्रह्म सर्वकारणकारणम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः। आकाशराजसुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकार्येषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेश्वरः। सायं प्रातः पठेन्नित्यं मृत्युः तरति निर्भयः।